नमस्कारः। मम नाम हसिता। अहं केन्द्रीयविद्यालये चतुर्थकक्षायां पठामि। ग्रीष्मकालस्य जून् मासे विरामसमयः भवति। जून् मासे सर्वे मिलित्वा अवकाशस्य कथा चर्चा कुर्वन्ति। विरामसमये अस्माकं मातामह्याः ग्रामे कुटुम्बसह गच्छामः। ग्रामे परितः प्राकृतिकपर्याचरणं मनोहराणि अस्ति। जून् मध्ये मम विद्यालय आरम्भं भवति। बहुकालानन्तरम् अहं मम मित्राणि मिलामि। सर्वे मिलित्वा अस्माकम् अवकाशस्य कथा चर्चा कुर्वन्ति। विरामसमय अनन्तरं मित्राणि मेलनं। विरामसमयः कोलाहलं सर्वे मम मनसि सन्तोषं भवति। जून् मासः एव मम अभिमतमासः इति उक्त्वा विरमामि। धन्यवादः।